नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनियसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च तारकाय च नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कुल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतर्याय च लाद्याय च नमः शष्प्याय च पेन्याय च नमः सिकत्याय च प्रवाह्याय च। ॐ इद्मश्च मे बहिर्च मे वेदिश्च मे धिष्णियाच्च मे सृचच्च मे चमसाच्च मे ग्रावाणच्च मे स्वरवच्च मे उपरवाच्च मे अधिशवणे च मे द्रोणकलशच्च मे वायव्यानि च मे पूतवृश्च मा आदवन्यश्च मे अग्नीन्द्रञ्च मे हविर्दानञ्च मे ग्रहाश्च मे सदश्च मे पुरोडाशाच्च मे पचताच्च मे अवभृतच्च मे स्वगाकारच्च मे इत्यष्टमोऽनुवाकः। नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः।